त्वया लोकदेवित्वं विष्णुनाद्भुतातं दधारय मां देवी पवित्रं कुरु चासनं तीक्ष्णदंष्टमहाकाय कल्पां तदनमोपमां भैरवाय नमस्तभ्यं नमद्यां दातुमर्हसि मुखश्चैकदन्तश्च कपिलो गजकन्नकः लम्बोदरश्च विकटो विघ्ननाशो गणाधिकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यत्पठे स्वनिजातपे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते धियगं स्मरामि लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः श्रीवाणी हिरण्यगर्भाभ्यां नमः श्री सीतारामाभ्यां नमः श्री शचीपुरन्दराभ्यां नमः ओं श्री अरण्यवसिष्ठाभ्यां नमः दुर्गायै नमः गणपतये नमः क्षेत्रपालाय नमः ओं वास्तुपुरुषाय नमः मातृभ्यो नमः पितृभ्यो नमः गुरुभ्यो नमः ओं आचार्येभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामाधिदेवताभ्यो नमः ओं सर्वेभ्यो देवेभ्यो नमः सर्वाभ्यो देवताभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः श्रीमद्भगवद्गोधान आचार्येभ्यो नमः प्रारंभकालः शुभमुहूर्तमस्तु इति भवन्तो ब्रुवन्तो प्रारंभकालः शुभमुहूर्तमस्तु सद्विराचम्यः प्राणानायम्य। सब लोग नाड़ी शोधन प्राणायाम करेंगे। अभी हम लोग संकल्प लेंगे विश्राम। जिनको अपना गोत्र याद नहीं काश्यप गोत्र या शिव गोत्र स्मरण करेंगे और जिनको राशि नक्षत्र याद नहीं शुभ राशि शुभ नक्षत्र। ओम श्री विष्णुर्विष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बद्वीपे भरतखण्डे भारतवर्षे महामेरोः शुभ उत्तरे पार्श्वे शालिवाहनसखे बौद्धावतारे श्री त्रिपुरसुन्दरी क्षेत्रे सध्यवत्पदे ख्वाजिनगर्यामस्मिन् वर्तमानकालव्यवहारिके बृहस्पति संवत्सराणाम मध्ये अद्य सिद्धार्थनाम संवत्सरे दक्षिणायने रवो वर्षाऋतो श्रावणमासे शुभे शुक्ले पक्षे अद्य तृतीयायां महापुण्यं सुपतिथौ वासरः वासरस्तो अद्य आदित्यवासरयुक्तायाम् एवं ग्रहगुणविशेषेण विशिष्टायां पुण्यायां पुण्यकाले महापुण्य शुभतिथौ श्रीवेदविज्ञानमहाविद्यापीठे विराजमानानाम् आत्रेयगोत्रोद्भवानां सर्वेषां भक्तमहाजनानां संकल्पितसर्वेषां यजमानानाम् अस्य श्रीयजमानस्य यजमान्याः गोत्रोद्भवस्य भवायाः। अपना अपना गोत्र का नाम उच्चारण करेंगे। नामधेयस्य नाम्न्याम् अपना अपना नाम उच्चारण करेंगे। जन्म नक्षत्रे जन्मराशो जातस्य जातायाः राशि और नक्षत्र का नाम उच्चारण करेंगे। और मन में जो भी इच्छा हो उसे मन ही मन उच्चारण कर लेंगे।
संकल्पित सर्वेषां यजमानानां सह कुटुम्बानां सपरिवाराणां क्षेमस्थैर्धैर्य विजय वीर्य शुभ अभय आनंद आयुवारोग्यैश्वर्यादि अभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं देशे विदेशेषु सनातन धर्म प्रचारकाद्येषु यशो लाभ प्राप्त्यर्थं गृहे लक्ष्मी निवारणार्थम् अष्टलक्ष्म्याः स्थैर्यता सिद्ध्यर्थं ये ते ग्रहाः अरिष्टस्थाने गताः तेषां ग्रहाणां शुभ एकादशस्थानफलप्राप्त्यर्थं नक्षत्रदशामार्गे क्रूरमहादशायां क्रूरान्तरमुक्तजनितजनिष्यमाणा सप्तविधा पापपीडा परिहारार्थं श्रीसूर्यगणपत्यम्बिका शिवविष्णुदेवता प्रत्यर्थं पञ्चामृतरुद्राभिषेकसहिता एकवारजलाभिषेकपोद्भगम् यथाशक्ति मिलितो द्रव्योपचारपूज्येन रुद्राभिषेककर्म संकल्पमहं करिष्ये तन्निर्विघ्नता सिद्ध्यर्थं महागणपतिप्रार्थनं च करिष्यम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनस्वन्नोतिभिः सेदसादनं श्रीमन्महागणपतये नमः वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ॐ कलशस्य मुखे विष्णो कण्ठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये माप्तकणास्मृतः कुक्षोगोसागरा सर्वे सप्तद्वीपवसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो यदर्पणः अङ्गे सुहितां सर्वे कलसन्तो समाश्रितः अत्र गायत्री सावित्री सान्तिः पुष्टिकरी तथाम् आजां तु देवपूजार्थं दुरितक्षयकारकाः सर्वे समुद्रसरितस्तीर्थानि जलदानदाः गङ्गे च जमुने चैव गोदावरि सरस्वती दद्मने सिन्धकावेरी जलेऽस्मिन् सन्निधिं कुरु इति कलशार्चनम् ॐ व्यापकमण्डलाय नमः ॐ मह्निमण्डलाय धर्मपदसकलात्मने नमः ॐ अर्कमण्डलाय अर्थप्रददादसकलात्मने नमः प्रणवेन ॐ इति जलमापूर्य ॐ सोममण्डलाय कामप्रदषोडशकलात्मने नमः चक्रमुद्रायां संरक्षा सुरविमुद्रयां मृतीकृत्य तारिक्षमुद्रानभिषीकृत्य शङ्खमुद्रां प्रदर्श्य ॐ बं पां च जन्याय विद्महे पद्मगर्भाय धीमहि तन्नो शङ्खः प्रचोदयात् शङ्खतीर्थं कलशोदकेन किञ्चिन्निक्षिप्य पूजोपकरणं सम्प्रोक्ष्य देवस्य मूर्ध्ने ते प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्ये स्थितं दोयं भ्रामितं गेयसवोपरि अङ्गलग्नमनस्याणाम् इदं दहेत् पुनः शङ्खे जलं पूरयित्वा गन्धपुष्पादिविर्विच्य देवस्य दक्षिणदिग्भागे स्थापयेत् ॐ यो वेदादो स्वरः प्रोक्तवेदान्ते च प्रतिष्ठितः तस्य प्रगतिलीनस्य यत्परस्वमहेश्वरः तस्य शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मस्य शिवस्य हरिसेन्द्रः सोऽक्षरः परमस्वराट्मतलाय नमः मृतलाय नमः सुतलाय नमः तलातलाय नमः महातलाय नमः पातालाय नमः भूलोकाय नमः भवल्लोकाय नमः सुहल्लोकाय नमः महल्लोकाय नमः जनोलोकाय नमः तपोलोकाय नमः सत्यलोकाय नमः चतुर्दश भुवनाधीश्वराय नमः उत्तरदण्डेश्वराय नमः इति विसज्जते ॐ दक्षेभ्यो नमः वृक्षेभ्यो नमः अप्सरेभ्यो नमः भ्यो नमः किन्नरेभ्यो नमः गोभ्यो नमः देवमातृभ्यो नमः मण्डपाश्रितदेवताभ्यो नमः जलगन्धाद्यवतारपूजां समर्पयामि ॐ पूर्वद्वारद्वारस्य नमः धात्रे नमः दक्षिणद्वारद्वारस्य नमः जन्नानवजन्नाय नमः पश्चिमद्वारद्वारस्य नमः विजयाय नमः उत्तरद्वारद्वारस्य नमः सङ्घनते नमः पुष्पनिते नमः द्वारपालपूजां समर्पयामि ॐ
भास्कराय विद्महे महादिव्यकराय धीमहि तन्नो आदित्यः प्रचोदयात्। श्री सूर्याय नमः। आवाहयामि स्थापयामि पूजयामि। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। श्रीमन्महागणपतये नमः। स्थापयामि पूजयामि। ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। श्री दुर्गायै नमः। स्थापयामि पूजयामि। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। श्री सांब सदाशिवाय नमः। आवाहयामि स्थापयामि पूजयामि। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। श्रीमन्महाविष्णवे नमः। स्थापयामि पूजयामि। आवाहित श्री सूर्य गणपतिंबिका शिव विष्णुदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि। आवाहयामि रत्नसिंहासनं समर्पयामि। पादारविन्दयोः वाद्यं वाद्यं समर्पयामि। हस्तयोः अर्घ्यं अर्घ्यं समर्पयामि। मुखारविन्दयोः आचमनीयं आचमनीयं समर्पयामि। ओम क्षीरे सोमाय नमः। सोमम् आवाहयामि स्थापयामि पूजयामि। ओम दध्मे वायव्ये नमः। वायम् आवाहयामि स्थापयामि पूजयामि। घृते नमः नमः। रविम् आवाहयामि स्थापयामि पूजयामि। ओम अग्ने विश्वेभ्यो देवेभ्यो नमः। विश्वान् देवान् आवाहयामि स्थापयामि पूजयामि। सवित्रे नमः। सवितारम् आवाहयामि स्थापयामि पूजयामि। आवाहित पञ्चद्रव्य देवताभ्यो नमः। जलगन्धादिपचार पूजां समर्पयामि। ओम आपो हष्टामयो भवस्तान ऊर्जे दधातनः। महेरणाय चक्षसे जोमस्य बलमोरसस्तस्य भादयते हनः। उषतीरिपमातरः तस्मा अरङ्गमाममो यस्य क्षयाय जन्मथा। आपो जनयथातनः। मलावकर्षस्नानं समर्पयामि। सुतमेतदेवस्वतस्तमवष्णियं भवावादस्य सङ्गते क्षीरस्नानं समर्पयामि। ॐ सद्योजातं प्रपद्यामि। सद्योजाताय वे नमो नमः। भवे भवेनादिभवे भवस्वमान् भवोद्भवाय नमः। दुग्धोदकस्नानं समर्पयामि। ॐ दधिक्राप्नो अकारिसं कृष्णोरस्वस्य वाजिनः। शुभभेनुमुखाकरप्रणहायज्ञं सिदारिसदादस्नानं समर्पयामि। ॐ वामदेवाय नमो। ज्येष्ठाय नमः। श्रेष्ठाय नमो। रुद्राय नमः। नमः कलविकरणाय नमो। बलविकरणाय नमो। बलाय नमो। बलप्रमथनाय नमः। सर्वभूतसमनाय नमो। मनोत्मनाय नमः। शुद्धोदकस्नानं समर्पयामि। शुक्रमसिज्योतिरसितेजोषि देवो वश्यविता पुनादशत्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घृतस्नानं समर्पयामि। घोरेभ्यो घोरेभ्यो घोरघोर सर्पेभ्यः सर्पसर्पेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः शुद्धोदकस्नानं समर्पयामि। ओम मधुवादादितायते मदक्षरं दिशन्धवः। माध्येन सन्तोषधे मदनक्तमतोषसे मधुमत्पार्थिपगुं रजः। मदद्योरस्तनप्यता मधुमां नो वनस्पतिर्मधुमागम् अस्तु सूर्यः। माध्येर्जावो भवन्दनाः। मदस्नानं समर्पयामि। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। शुद्धोदकस्नानं समर्पयामि। स्वादोत्पस्वदिव्याय जन्मने स्वादरेन्द्राय शुभवीतनाम्ने स्वादरमित्राय वरुणाय वायवे बृहस्पतये मधुमागुम्मदाभ्यः। ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्राह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवं। शुद्धोदकस्नानं समर्पयामि। क्षीरं दधिघृतं चैवामृतशर्करयान्वितं पञ्चामृतं ग्रहाणेन जगन्नाथ नमस्तुते। फलपञ्चामृतभिषेकस्नानं समर्पयामि। ॐ भद्रं कर्णेभिः शृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्त्रीरम्यैस्तुष्टवागुंसस्तनोभिः दिशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्वाहा।
विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सत्त्वं खलुविदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वस्मि सत्यं वस्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवधातारम् दानुचानवशिष्यम् अपपश्चात्तादव पुरस्तादवोत्तरात्तादव दक्षिणात्तादव चोद्भ्रात्तादवाद्धरात्ताद सत्पदो मां पाहि पाहि शमन्तात् ब्रह्माण्मयस्त्वं जन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोषि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं दैलयमेस्यति सर्वं जगदिदं जगत्प्रत्येति तं भूमिरापो नलो निलो नवः तं चत्वारि पात्रयानि तं गुणत्रयातीतः तमवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः तां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्त्वमिन्द्रस्त्वमग्निस्तं वायुस्त्वमसूर्यस्त्वमचन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादें पूर्वमच्चार्यवर्णादें सदनन्दरं धनुस्वारः परतरः अर्धेन्द्रशतं दारेण रुद्धम् एतत्तममनुष्यरूपं गकारः पूर्वरूपं नकारो मध्यमरूपं धनुस्वारश्चान्त्यरूपं बिन्दुरक्तररूपं नादः सन्धानम् सैषा गणेश विद्या गणगुरुसिहे न च गायत्री छन्दश्री महागणपतदेवतां गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैस्पूजितं भक्तानुगम्बिनं देवं जगत्कारणमच्युतम् आवद्भूतं च सृष्ट्यादो प्रकृते पुरुषात्तरं देवं ध्यायसि यो नित्यं स योगी योगिनां वरः नमो प्रातपदये नमो गणपतये नमः प्रमदपदये नमस्त्यस्तु लम्बोदराय गतन्दाय विघ्नविनाशिने शिवसुताय श्रीवर्धमोक्तये नमः एतत्तसेत संज्ञोधीते सद्ब्रह्म भूयाय कल्पते स सर्वविघ्नेन बाध्यते स सर्वत्र सुखमेधते स पञ्च महापापा प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्र धीयानो विघ्नो भवति धर्मार्थकाममोक्षं विन्दति तमथर्पसेर्समशिष्याजनदेयं यो योति मोहादाश्चति पापीयान् भवति सहस्रावर्तनाद्येयं गाममधीते तं दमनेन साधते तनेन गणपतिमभिषिञ्चति सवाग्ने भवते चतुर्थ्यामनष्टपते सविद्यावान् भवते ब्रह्माद्यावरणं विद्यानवभेति कदाचनेति यो दूत्मां कुरे यजते सविश्रवणोपमो भवति यो लाजेर्यजते स यशोवान् भवते भवते यो मोदकसहस्रेण यजते सवां चिदफलमवाप्नोति यस्याद्य समिद्धर्यजते स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सन्नग्राहयत्वा सूर्यवर्चस्वे भवते सूर्यग्रहे महानद्या धोबा दत्त्वा सिद्धमन्दो भवते महाविघ्ना प्रमुच्यते महादोषा प्रमुच्यते महापापा प्रमुच्यते महापत्यवाजा प्रमुच्यते स सर्वविद्भवते स सर्वविद्भवति य एवं वेद इत्योपनिषदं सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे ओम शांति शांति शांतिः ओम अस्य रुद्राध्यात्महामन्दस्य अघोरुषिः अनष्टछन्दश्री संकटशरणमूर्तिस्वरूपो जोषावादित्यः परमपुरुषः स रुद्रो देवता नमः शिवादेति बीजं शिवतरादेति शक्तिः महादेवादेति कीलकं श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे अभिषेके विनियोगः अग्निहोत्रात्रङ्गष्ठाभ्यां नमः वर्षपूर्णमासात्रे लज्जनेभ्यां नमः चातुर्मासात्रे
मध्यमाभ्यां नमः गरुडसुबन्धात्मनामिकाभ्यां नमः ज्योतिष्टमात्मने कनिष्ठिकाभ्यां नमः सर्पकत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दरसुबन्नमासात्मने शिरसि स्वाहा शिखादेवसुरानुसुबन्धात्मने कवचायुहं ज्योतिष्टमात्मने नेत्रत्यजाय भूषणा सर्पकत्वात्मने अस्त्राय पडं भूर्भुवस्वरो मिलितिक्नं दहध्यानम् आपातालनवस्तनां भुवन ब्रह्माण्डमाविस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवां दामुदेः मेघमेशमनिशं वृत्तानपाङ्काञ्जपन्ध्यादे दृश्यदे द्रुपदं विप्रोऽभिसंसेत् शिवं ब्रह्माण्डं व्याप्तदेहावजते मुरजाभासमानाभुजङ्गे गण्डे कालाकपट्टाकलितशशिकलास्तण्डकोदण्डहस्ताः रक्षारुद्राक्षमाला प्रणतभयहरा साम्भवा मूर्तिभेदा रुद्रासे रुद्रसुप्तः प्रकटतिनिववान प्रयच्छन्दसोक्षम् कैलासशिखरे रम्ये सङ्गरस्य शिवालये देवता सत्रमोदन्ते तन्मे मनसि वसङ्कल्पमस्तुं शुद्धस्फटिकसङ्कासं शुद्धविद्यामदायको शुद्धं पूर्णं चिदानन्दं सदा शिवमहं भजे ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनस्सन्मन्नोतिभिश्चेदसादनं श्रीमन्महागणपतये नमः ॐ संचमे मयस्तमे प्रियं च मे कामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे दत्ता च मे क्षेमश्च मे सतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे वृषश्च मे श्रीरं च मे रजश्च मरुतं च मे मृतं च मे जक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुगं च मे शयनं च मे शूषा च मे सुदिनं च मे ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोदर्शवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः शिवं बभूवते धनुः शिवासरप्यायातपदजानो रुद्रमुदया जाते रुद्रशिवा तमोरघोरा पापकासिनी गिरिशं ताभिचाकसे हे यामेशं गिरिसन्तहस्ते विवरसस्तवे शिवां गिरित्रदां कुरमाहितं से पुरुषं जगता शिवेन वचसा त्वा गिरिसाक्षावदामसे सर्वमिज्जगदयक्ष्माकं सुमना असता अध्यवोचदधिभक्ता प्रथमोदयेभ्यो विशका अहेकं सर्वाञ्जम्भयन् सर्वासयातु धान्यः असोजस्ताम्रो अरुणोदवभृष्यमङ्गलः ये चेमागुं रुद्रा अभितो दक्षस्रता सहस्रसो वैसागुं हेडहेमहे असोजो वसत्पतिनीलग्रीवो विलोहितः उदीनं गोपा अदुसन्नदुसन्नुतः यः उदीनं विश्वा भूतानि चतुष्टो मृडयातिनः नीलग्रीवाय सहस्राक्षाय मेढुसे अथोदेयस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमञ्च धन्वनस्तमुभयोराप्नोद्य याश्चते हस्तैषवपराता भगवो वपा अपतत्यधनुष्टगुं सहस्राख्यसते सुते निशीदसल्यानां मुखासिवो नः सुमना भवा विद्यं धनुः कपर्दिनो विशल्यो बाणवागुं उदाने सन्नस्य इषव आभुरस्य निजङ्गतिः हेतर्मे लुष्टमहस्ते बभूवते धनुः त्वयास्मान् विश्वतस्त्वमयश्मया परिभुजा नमस्ते स्वायुधायानादताय दुष्णवे भाभ्यामुदते नमो बाहुभ्यां तव धन्मने परिते धन्मनो हेतिरस्मान् ऋणक्तु विश्वतः अथो यशुधिस्तमारे अस्मन्निदेहित श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिन्द्राय त्रिशीमते पथीनां पतये मप्लुसाय विद्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथापि नक्षेत्राणां पतये सूताय हंजाय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिज्याय कक्षाणां पतये नमो नमः भुवं तदेवारिवस्कृतायोषधीनां पतये नमो नमः उच्चेद्घोषाय कन्दयते तप्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वानां पतये नमः
नमः सहमानाय नित्याधिनीनां पतये नमो नमः कगुभाय निषङ्गिणे स्तेनानां पतये नमो नमः निषङ्गिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमः निचेरवे परिचरायारण्यानां पतये नमो नमः सिकाभिभ्यो जिघागं सद्भ्यो मुष्णतां पतये नमो नमः सिमद्धो नक्तन्तरद्धप्रकुन्तानां पतये नमो नमः श्नेषणे गिरिचराजकुलंचानां पतये नमो नमः इषुमध्यो धर्मावभ्यश्च वो नमो नमः आतन्मानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो वशुजभ्यश्च वो नमो नमः सद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च जानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमः नमः आप्याधिनेभ्यो विविध्यं देभ्यश्च वो नमो नमः गुणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमः गुच्छेभ्यो गुच्छपतिभ्यश्च वो नमो नमः प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपे वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः संगहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः निसुगभ्यो धन्वगभ्यश्च वो नमो नमः मृगजभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवासितकण्ठाय च नमः कपर्दिने च क्षिप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिसाय च शिवविष्ठाय च नमो मेरुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आसवे च जिराय च नमः सीभ्याय च सेभ्याय च नमः ओर्म्याय च वस्पुन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च पदसत्याय च नमो जाम्याय च क्षेम्याय च नमः पुरवर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुषेणाय च सुरथाय च नमः सूराय च विवन्दते च नमो रक्मिणे च वरूथिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो द्वन्द्वभ्याय च हरण्याय च नमो धृष्णवे च प्रमुसाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमस्तेष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वध्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वृष्याय च नमो मेध्याय च विद्युत्याय च नमो एघ्र्याय च तप्याय च नमो वात्याय च रेस्म्याय च नमो वास्तप्याय च वास्थुपाय च ओम नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्थेभ्याय च कूल्याय च नमः पाद्याय च वाद्याय च नमः प्रतरणाय चोत्तरणाय च नमः आताद्याय च लाद्याय च नमः सस्भ्याय च फेन्याय च नमः श्रीकत्याय च प्रवाध्याय च नम इरिण्याय च प्रपथ्याय च नमः किगुंसिराय च क्षयणाय च नमः कपर्दिने च पुलस्तदे च नमो गोष्ठ्याय च गुह्याय च नमस्तल्प्याय च गेध्याय च नमः काट्याय च गौभरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसप्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ओप्याय च सोप्याय च नमः पर्णाय च पुण्यसत्याय च नमो पकुर्माणाय च
विघ्नते च नमः क्षीरते च प्रक्षिरते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो वक्षीणकेभ्यो नमो विचिन्वक्तेभ्यो नमः निर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहितां येषां पुरुषाणामेषां वसूनां मा भेत्मा रोमो येषां किञ्चना ममता याते रुद्रशिवा तनो शिवा विश्वाहवे सजे शिवा रुद्रस्य वेसति तजानो मृडजीवसे मागं रुद्राय तवशे कपर्दिने क्षयत्रीराय प्रभरामहे मतिम् यथा नः समसद्विपते चतुष्पदे विश्वं पृष्ठं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्वति क्षयत्रीराय नमसा विधेमते आराप्ते गोघ्न उदपूरुषग्ने क्षयत्रीराय सुन्नमस्मेते अस्तो रक्षाजनो अधिजदेव ब्रूह्यदा च नः सत्त्वयच्छद्दिवर्हाः स्तुहि श्रुतं कर्तसदञ्जवानं मृगन्न भीमामुपहन्तमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपमं तुषेणाः परिणरुद्रस्य हेतुर्गुणक्वपरित्येषस्य दत्मतिरघायोः अवस्थिरामगवद्यस्तनस्वमेभ्यस्तोकायतनयाजं मृडय मेढुष्टवशिवतमा शिवो नः सुमना भव परमे वृक्ष आयतं निधाय कृत्यं वसान आचन पिनाकं विप्रदागहे विकिरितपिलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयो नमस्मन्निपवं तुताः सहस्राणि सहस्रसारे रुद्रादिभूम्यां ते साकं सहस्रयजने बधन्वानि तन्मषे अस्मिन्महत्यर्णवेऽन्तरिक्षे ममाधि नीलग्रीवाशितिकण्ठा सर्वा अदक्षमाचराः नीलग्रीवाशितिकण्ठादिपगं रुद्रा उपस्थिताः ये वृक्षेषु स्वस्तिन्दराणि नीलग्रीवापि लोहिताः ये भूतानामधिपतयोऽपि शिखासकपर्दिनः ये अन्येषु विविध्यन्ति पात्रे सोऽपिपतो जनान् ये पथां पथि रक्ष एलप्युतायप्युतः ये तीर्थानि प्रतरन्ति शुकावन्तो निषङ्गिणः य एतावन्तश्च भूजागुंसश्च दिश रुद्रापि तस्थिरे तेषागं सहस्रजने बधन्वानि तन्मषे नमो रुद्रेभ्यो देवपृथिव्याम्येऽन्तरिक्षे ये दिव्ये सामन्दं वातो वर्षमि च वस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोद्धास्तेभ्यो नमस्ते नो मृडयन्तु तेजं जिस्म यश्च नोद्वेष्टितं पूजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वार्गमिव बन्धनात् मृत्युर्मुक्षीयमामृतात् यजुरुद्रो अग्नोज अप्सोज ओषधीश यजुरुद्रो विश्वाभवना विवेश तस्मै रुद्राय नमो अस्तु तमष्टहीजस्य सोषुधन्माजो विश्वस्य क्षयति भेषजस्य लक्ष्वा महेशलो मनसाय रुद्रं नमो हृद्देवमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो जग्नं सीमाभिमर्शनाः ये ते सहस्रमयितं पासा मृत्योर्मत्याय हन्तवे तान् यज्ञस्य मायया सत्पानमयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरस्य रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व सदा शिवो ॐ अग्ना विष्णो सजो ससेमा बद्धन्तु मां गिरहतं नेत्रादेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे पशुतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रुतिश्च मे ज्योतिश्च मे सुखश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहस्रमायुश्च मे जराजमात्मा च मे तनोश्च मे सत्मज मे पद्म च मेऽङ्गानि च मे स्थानि च मे पुरग्नोषि च मे शरीराणि च मे
ज्येष्ठं च महाधिपत्यं च मे मन्यश्च मे भामश्च मे भश्च मे जयमा च मे महिमा च मे परिमा च मे वश्मा च मे दाखुजा च मे बुद्धं च मे बुद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे चातं च मे च निश्यमानं च मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपतं च मरुद्धं च मरुद्यश्च मे कप्तं च मे मतिश्च मे सुमतिश्च मे सं च मे भयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे प्रवीणं च मे यन्ता च मे रक्ता च मे क्षेमश्च मे धृतिश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रशश्च मे शीलं च मे लयश्च मरुतं च मे मृतं च मे जक्ष्मं च मे नामयच्च मे जीवादश्च मे द्वियद्धायत्तं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे शूषा च मे सुदिनं च मे ओर्च मे सोन्नता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वष्टिश्च मे जयित्रं च मोद्भिद्यं च मे रजश्च मे राजश्च मे पुष्टं च मे पुष्टिः च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतनं च मे गतिश्च मे कोयवास्मन्नं च मे ह्युश्च मे व्रीहयश्च मे जवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे नमश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे तपो च मे श्यामं च मे लोहं च मे अग्निश्च महापश्च मे विरुधश्च म औषधयश्च मे कुष्ठपत्यं च मे कृष्टपत्यं च मे राम्याश्च मे बसव आरण्याश्च मे यज्ञेन कल्पन्ता वित्तं च मे विद्यश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मर्थश्च मयमश्च मतिश्च मे गतिश्च मे अग्निश्च महिन्दश्च मे सोमश्च महिन्दश्च मे सविता च महिन्दश्च मे सरस्वती च महिन्दश्च मे पूषा च महिन्दश्च मे बृहस्पतिश्च महिन्दश्च मे मित्रश्च महिन्दश्च मे वरुणश्च महिन्दश्च मे तुष्टा च महिन्दश्च मे धाता च महिन्दश्च मे विष्णुश्च महिन्दश्च मे अश्विनो च महिन्दश्च मे मरुतश्च महिन्दश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महिन्दश्च मे अन्तरिक्षं च महिन्दश्च मे द्योश्च महिन्दश्च मे दिशश्च महिन्दश्च मे मूर्धा च महिन्दश्च मे प्रजापतिश्च महिन्दश्च मे अगुंसोश्च मे रश्मिश्च मे दाभ्यश्च मे धिपदे च मोपागुंसोश्च मे अन्तर्यामश्च मयीन्द्रवायवश्च मे मयित्रा वरुणश्च माश्विनश्च मे प्रतिपस्थानश्च मे शुक्रश्च मे मन्धी च महाग्रयणश्च मे वैश्वदेवश्च मे मरुत्पतीजाश्च मे माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पोष्णश्च मे पात्नीपतश्च मे हादिजोजनश्च मे यद्मश्च मे बर्हिश्च मे वेदिश्च मे धृष्णिजा च मे शुचश्च मे चमसाश्च मे ग्रावाणश्च मे सर्वश्च मे उपरवाश्च मे दिशवणे च मे द्रोणकलशश्च मे वायव्यानि च मे प्रोतपुच्च आधमनीयश्च महाग्नेनं च मे हवद्धानं च मे दुहश्च मे सदश्च मे पुरूडासा च मे पचताश्च मे पप्लुतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे शोद्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्योश्च मे शक्वादिरङ्गलज्योतिषश्च मे यज्ञेन कल्पतामोक्ष मे साम च मे स्तोम च मे यजो च मे दीक्षा च मे तपश्च मे ऋतं च मे पृतं च मे अहोरात्रयोर्वृष्ट्या बृहन्तसन्तरे च मे यज्ञेन कल्पेताम् गर्भाज मे वत्साश्च मे तवी च मे त्यवी च मे दित्यवाच्च मे दित्योही च मे पंचाविश्च मे पंचावी च मे तिवस्सश्च मे तिवस्साज मे तद्यवाच्च मे तद्योही च मे पष्टवाच्च मे पष्टोही च मुक्षा च मे वसा च मे ऋषभश्च मे देहं च मे नुड्वां च मे धेनुश्च महाजुर्यज्ञेन कल्पन्तां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां पुंसोऽस्मै यज्ञेन कल्पतां मनो यज्ञेन कल्पतां दायज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम्
एकादमे तिस्रश्चमे पञ्चदमे सप्तदमे नवदम एकादशदमे त्रयोदशदमे पञ्चदशदमे सप्तदशदमे नवदशदम एकविंशतिश्चमे त्रयोविंशतिश्चमे पञ्चविंशतिश्चमे सप्तविंशतिश्चमे नवविंशतिश्चमे एकत्रिंशत्चमे त्रयस्त्रिंशत्चमे चतुस्रश्चमे अष्टोदमे द्वादशतमे षोडशतमे विंशतिश्चमे चतुर्विंशतिश्चमष्टाविंशतिश्चमे द्वात्रिंशत्चमे सप्तविंशत्चमे चत्वारिंशत्चमे चतुश्चत्वारिंशत्चमे अष्टाचत्वारिंशत्चमे वाजश्च प्रसवश्च बीजश्च गतश्च सुपश्च मूर्धा च विष्णीजश्चां च जनश्चान्तश्च भुवनश्च भुवनश्चाधिपतिश्च मिडादे महोरवनो जग्नने बृहस्पतिरुक्थामदानशकं च सद्यस्वे देवास्सोक्तवाचः पृथिवीमादत्मामा हिगंसेर्मदोनिष्ये मदजनेसे मदवक्ष्यामि मदवदिष्यामि मदवदिं देवेभ्यो वाचमत्या सुखं शुश्रूषेण्यामनस्ये हस्तं मा देवा बन्धुशोभादे पितरो न वदन्तों सां दिस्सां देहे अग्निहोत्राग्ने हृदया जनमः दर्शपूर्णमासाग्ने सरस्वस्वाहा चातुर्मास्याग्ने सजादेवषडा निरुडवसुबन्धाग्ने कवचाजहं ज्योतिष्ठमात्मन्यत्तत्यजा च भूषण सर्पगत्वात्मने अस्त्राय पटं भूर्भुवस्वरो मिलिदिग्निमोघः शुद्धस्फटिकसङ्गासं शुद्धविद्यां प्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे ॐ जातवेदशे सुनवामशोमवराति यतो निदः दिवेदः धनः परिषदति दुर्गाणि विश्वानावेव सिन्धं दरितात्यग्निः तामग्निवत्नां तपसा जलं दिन्मयिरोदनं कर्मफलेषु दुष्टा दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारजानभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओस्तपृथ्वी बहुलानवद्भि भवातोकाजितनयाजि संज्ञोः विश्वानि नो दुर्गः जातवेदः सन्धन्ननावादुरितादिवर्षि अग्ने अद्रिवन्मनसा गृणानोऽस्माकं वद्भिरितातनोना ऋतनादितकं सहमानमग्नमग्निकं भवेम परमासतस्तात् तनः परिषदति दुर्गाणि विश्वाक्षामद्देवोपदिदुरितात्यग्निः रत्नोषिकमेद्योद्धरेषु सनात्कहोतानभ्यस्तु स्वस्ति स्वां दाग्ने तममं विप्रयस्वास्मभ्यं जसोहगमायजस्व गोभरजुष्टमयजोनुशक्तं दवेन्न विष्णोरनुसन्दरेम नागस्य पृष्ठमभिषं वसानो वैष्णवं लोकजमादिजन्ताम् ॐ गात्याजनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ तत्सन्नो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेसजं सन्नो अस्तद्विपदे संचतुष्पदे ॐ शान्तिः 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 नमो ब्रह्मणे नमस्तग्नये नमः पृथिव्यै नमः औषधिभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहदे करोमि ब्रह्मभोर्भुवश्वरो अमृताभिषेको अस्तु महाभिषेकस्नानं समर्पयामि।